ओम हरि ओम गंगे च मने च गोदावरी सरस्वती नर्मदे सिन्धु कुरु रुद्रगया गंगा प्रवास पुष्करण एतानि पुण्यतीर्थानि आरात्रिककाले भवन्ति विष्णोर्विष्णु अद्य पुण्यानि। मार्गशीर्षे च शुक्ले च षष्ट्यां च शनिवासरे धनिष्ठा कुम्भराशौ श्रीचन्द्रमासि शुभतिथौ वृश्चिकायां च दिनेशो श्रीशुभांशुविकीर्ते बोरगावीति सद्ग्रामे सचिनालय भुवने गोळन्त्रा गौतमावसि कैलासलोचनाश्रिता करिष्येऽहमभिषेकं कनकेशबुधेश्चयुः सती स भक्तसेवायां किशोराग्रजरूपिण धीरज ललिता राम भक्तानामपि सेवया सेवितो भगवत्या कनकधारयाशिषा सेवमानश्च संसारे सन्तसद्गुरुरूपिणा श्रीकृष्णाङ्कित हेमन्त हिमतमरुतिभिश्च ॐ प्रकाशेन राकेशो जय प्रकाश विजयः कमलापुत्र सतीशो दीपचरणसज्जनः ज्ञानप्रसादभक्तेन वीरसिंहद्विसज्जनो राजकुमार गोपाल माधवानिलमुरली मोहन विजयभ्यञ्च गजानना द्विसज्जनो प्रीतिश्च ममतायुक्ता भाग्यश्री चानुराधया प्रावीणारुणया युक्ता जया प्रियात्मकारिणी सन्तोष सञ्जय मत्या कुर्वन्तु कर्ममातुलं स्वराजो ओङ्कारध्वन्यानिनादतं दिने दिने जगन्नाथो परं पूज्यो हरिहरात्मको गुरुः श्यामा सुन्दर विश्वम्भराभ्यामस्तु कुलक्रम जय दाशरथि नारायणश्च पितृपुरुष ईशाना श्रीकराभ्यं च माधव कुलरक्षका श्रीकृष्ण विघ्न कैलासो वैद्य गोपी वसुप्रिया नृसिंह रामभीमिश्च सर्वे वैकुण्ठवासिनः भारद्वाजीय गोत्रेण राधा वैदेयति प्रिया श्रीगणेशमतिभ्यं च सुवर्णिवद्यशैत्यं भरत कृष्णभीमिश्चार्जुन मधुत्रिलोचन सोना पद्मावती कुन्तुसा वासन्ती च चञ्चला मातृकुलपितृ सर्वे जगन्नाथादिमातुलाः सर्वे सन्तु सदैव श्रीवैकुण्ठमाश्रितपितरः। हरि ओं कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। ॐ शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं सुवर्णं लक्ष्मीकान्तं कमलनयनं योगिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं नीलाचलनिवासं नित्याय परमात्मने बलभद्रसुभद्रनाथाय नमो नमः। ॐ नमस्ते महामाये श्रीपीठेश्वरपूज्यते सकलकलकदाहस्य महालक्ष्मी नमस्ते नमस्ते करुणाघोडे कोलासुरभयङ्करि सर्वपापहरे देवी महालक्ष्मी नमस्ते। ओम या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै नमः नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दुर्गारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु विश्वकल्याणकारकरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। हरि ओम श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव हे नाथ नारायण वासुदेव हे नाथ नारायण वासुदेव। त्वमेव माता पिता त्वमेव त्वमेव बन्धुता त्वमेव त्वमेव विद्याधनं त्वमेव त्वमेव सर्वं मम देव। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। अर्पणमस्तु। ओम श्री गुरुचरणाभ्यां नमो नमः। श्री गुरु गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देव महेश्वर गुरु सख्य तस्मै श्री गुरवे नमो नमः। ओम सर्वविध कल्याणं कुरु प्रभु सर्वेषां मङ्गलं कुरु। हरि ओम सर्वेषां मङ्गलमस्तु। कोऽपि दुःखी न भवतु, सर्वेषाम् उद्धरणं कृति भवतु, सर्वे सुखेन तिष्ठन्तु। गृहे यथा लक्ष्मीनारायणयोः पूजनं सर्वत्र भवतु इति धिया मम यत् कर्मं करोमि तत्सर्वं श्रीलक्ष्मी अर्पणमस्तु। सर्वजनहिताय श्रीलक्ष्मीशृङ्गार श्रीचरणेषु समर्पितमस्तु। ओं श्रीनारायण नमस्ते। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव हे नाथ नारायण वासुदेव। ओं विश्वगर्भाय नमो नमः। ओं विश्वगर्भाय नमो नमः। ओं विश्वगर्भाय नमो नमः। ओं सर्वे विश्वेऽस्मिन् कोऽपि क्षुधार्ततृषार्तो भवतु, सर्वेषाम् उद्धरणं प्रति भवतु। ओं श्रीलक्ष्मीसिंहाय नमो नमः। ओं सर्वलक्ष्मीसिंहाय नमो नमः। ओं श्रीलक्ष्मीसिंहाय नमो नमः। ओं त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं प्रभावकमे मुक्तमुखमामुदय नमो नमः। नमो नमः। ॐ गणानन्तः गणपतिगुं हवामहे प्रियाणन्तः प्रियपतिगुं हवामहे निधीनन्तः निधिपतिगुं गणनाथाय नमो नमः। ॐ श्री गुरुचरण सरोजरज निज मन मुकुर सुधारि बरनौ रघुबर विमल जस फलचारि। ओं हनुमते नमो नमः। ओं त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं नमो नमः। नमो नमः नमो नमः। हरि ओम उग्रं रमणर्वातामकं सिंहं शरणवदं नमामि नृसिंहाय नमो नृसिंहाय नमो नमः। हरि ओम नमः भगवते वासुदेवाय बालाजी नारायण बालाजी नारायण बालाजी नारायण नमो नमः। हरि ओम राम रामाय नमः राम रामाय नमः राम रामाय नमः राम रामाय नमो नमः। ओम क्लीं कृष्ण गोपीजन वल्लभाय नमः क्लीं कृष्ण गोपीजन वल्लभाय नमो नमः। हरि ओम ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो प्रचोदयात् गायत्री देवी नमो नमः। ओम गंगे जमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु नदे गंगा प्रसन्न पुण्यतीर्थानि देव पूजन काल भवन्तु गंगादि सप्तमातृका दिव्य नमो नमः। ओम दुं दुर्गाय नमः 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 दुं दुर्गाय नमो नमः। ओम कर्णधाराय नमः कर्णधाराय नमः कर्णधाराय महालक्ष्मी स्वरूपिणी कर्णधाराय नमः। ओम कर्णधाराय नमः कर्णधाराय नमो नमः। ओम पावकान सरस्वती वाजे वाजे जग्गी मुजर सरस्वती नमः सरस्वती नमो नमः। ओम सिंह सीताय नमः सिंह सीताय नमः सिंह सीताय नमः सिंह सीताय नमः सिंह सीताय नमो नमः। ओम राम राधाय नमः राम राधाय नमः राम राधाय नमः राम राधाय नमो नमः। हरि ओम ओम गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देव महेश्वर गुरु सत्य परम तस्मै श्री गुरवे नमो नमः। गुरुदेवाय नमः गुरुदेवाय नमः। ओम लक्ष्मीनारायणाभ्यां नमो नमः लक्ष्मीनारायणाभ्यां नमो नमः लक्ष्मीनारायणाभ्यां नमो नमः। सर्वविध कल्याण गुरु लक्ष्मीनारायणाभ्यां नमो नमः। ओम लक्ष्मीनारायणाभ्यां नमो नमः। सर्वेषां मङ्गलं भवतु सर्वेषां। ओम श्री नारायण नमो नमः। जत्माया प्रभु श्री लक्ष्मी अर्पणमस्तु। ओम श्री नारायण नमो नमः।